श्री बेजावर मठ अधिशानम श्री विश्वेशतीर्थ तीर्थ श्री पदाना प्रेरणया कर्तुम अकर्तुम अन्यथा कर्तुम समर्थस्य श्री भारती रमण मुख्य प्राण अंतर्गत श्री महाविष्णु अनुग्रहसि तीर्थम यथा शक्ति यथा मति भगवत भक्तैहि साकं श्री विश्वेश श्री पदेहि स्वप्न सूचिता श्री विष्णु सहस्त्रनामा स्तोत्र परायं नमः त्रय मंत्र तप्तम वयम सर्वे कुर्मः अनुग्रहामतेहि ओम श्री विष्णु सहस्राम स्त्रो भव्याषि छंद श्री श्री देवता, श्री महाविष्णु देवता विश्वी श्रीमहादेवता श्रीमहासाद सिद्धि ओम विनियमो भगवते वासुदेवाय ओं विश्वाय नम ओ

ईश्वरो विक्रमीधन्विमेधविक्रमक्रमःत्तमोदरा दर्शः कृतज्ञः कृतिरात्मवान् सुरेशरणं शरमा विश्वरेता प्रजा भवः अहसंवत्सरो व्यालप्रत्ययः सर्वदर्शनः अजः सर्वेश्वरसिद्ध्यसिद्धिः सर्वाधिरच्युतः वृषाखपिरमेयात्मा

विश्वयोने पुनरवसहु उपेंद्रो वामनप्रम शरमोहस्य चिरर्जितः अतीन्द्र संग्रह सरगोचतात्मानियमो यमः तेत्यो इत्यसुरयोति वीरह मानवो मधु अतीन्द्रियो महानो योमं चो महाबलः महाबुद्धर महावीरयो महाशक्तिर महाजतिनी

अधो गुरुशास्ताविशतात्मा सुर्याः गुरुर्गुरुतमो धराक्रमः निमिषो निमिषसीवाचस्पतिरुदारथी अग्रणी ग्रामणि श्रीमान्या यो नीता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संक्रमरधनः अहसं वरतको बनिर्निरोधरणी धरह सुप्रसर प्रसन्नआत्म विश्वจิต विश्वभक्ति सुहु सत्कारता सक्तरत सधर नरनात्रय नोम नरह असंखीयो प्रमियात्मा विशिष्ट शिष्ट कृत्सिति सिद्धार्थ सिद्ध संकल्प सिद्धि रसिति ऋषा वृषभो ऋषा भो वरधनो ऋषा परमार ऋषो तरहा परधनु परधमन निस्तरे वित्तश्रद्धिसागरहा सुबुदोदरोधरोवाकुमाहिंद्रो वसुदो वसुहो नहीं करु पो प्रहत्रु पश्य प्रविष्टप्रकाशना हं ओदस्तेजो द्वितीधरप्रकाशात्मा प्रतापना हं

इष्टो विशिष्टशिष्टेष्टशिखण्डीनहुषो वृषः क्रोधः क्रोधकृत्करता विश्ववामहीधरः अच्युतः प्रतितः प्राणप्राणतो वासवानुजः अपां निधिरधिष्ठानमत्तः प्रतिष्ठितः स्कन्धस्कन्धधरोधुरयोरतो वायुवानः वासुदेवोरवध्यानुरादिदेवः पुरन्दरः अशोकस्ताशोरशोरधनेशर अनुकूलशतावर पद्मी पद्मीक्षण पद्मिंदाक्ष पद्मगर्भ शरीरभूत महरदिद्धो वृद्धात्मा महाक्षो गुड़ध्वज अतुशर भोगीम सामयज्ञो हर हरी सर्वक्षण

अरे दे परम स्पष्टस्तुष्टः स्पष्ट सुभेक्षणः रामो विरामो विरजो मार्गोनीयो नयोनयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविरुद्धतमः वैकुंठपुरुषश्र प्राणप्राणप्रणवः पृथुः हिरण्यगर्भशत्रुज्ञो व्याप्तो वैरोद्धोक्षतः ऋतुसुदर्शनकालः परमेश्ठी परिग्रहः उग्रस्संवत्सरो दक्षो विश्रामो विश्वदक्षिणः महाकोशो महाभोगो महाधनः अनिर्विणस्तविष्टो भूधर्मयूपो महा नक्षत्रनेमिरनक्ष्यो महेतिष्ठतसत्रं सताङ्ग्रिः सर्वदर्शीभिमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुहृतस्सुमुखोषुख ्यात्सरोत्नोधने <Sýstas> <Sýstas> <Sýstas>

आनन्दो नन्दरो त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो विधिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत महावराहो गोविन्दश्रुषेण कनकाङ्गदी गुह्यो गभीरोगहनो गुप्तश्चक्रगदाधरः वेधा स्वाङ्गोचितः कृष्णो दृढसङ्कर्षणोच्चुतः वरुणो वरुणो वृक्षः पुष्कराक्षो महान् दीवनमाली हलायुधः आदित्यरादित्य सहिष्णुरगतिसत्तमः सुधन्वाखण्डपरशुरतारुणो द्रविणः प्रदः दिवस्पृक्सर्वद्रिव्यासो वाचस्पतिरयोनितः त्रिसामासामत्सामनरवाणम्भेषजम्भिषक संन्यासकृच्छामिश्शान्तो निष्ठा शान्तः परायणं शुभाङ्गशान्तितस्रष्टा कुमुदः कुवलेशयः गोहितो गोपत्र गोप्ता वृषभाक्षो वृषप्रियः अनिवरति निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्स वत्स श्रीवात्स श्रीरश्रीश्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीपरश्रेयश्रीमान् लोकत्रयाश्रयः स्वच्छस्वङ्गशतानन्दो नन्दरज्योतरगणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्नसंशयः उदीर्ण सर्वतश्चक्षुरनीश शाश्वतस्थिरः भूषयो भूषणो भूत्रशोकनः अर्थिष्मान्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतप्रद्युम् विक्रमः कालनिह वीरशौरिशौरिजनेश्वरः त्रिलोकात्मा त्रिलोकेशकेशव केशि हरिः कामदेवः कामपालः कामीकाण्डकृतागमः अनुर्देहवरविष्णरवीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्म कृद्ब्रह्म ब्रह्म ब्रह्मविवरधनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्रह्मणप्रियः महाक्रमो महाकरमहातेजमहोरगः महाकृतरमहायज महायज्ञो महाहरिः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वसुदेवो वसुरो वसुमनाहरिः सत्कृत सत्त सत्ता सत्परायण शूरसे नो येष्ठ संवासुन भूतावासो वासुदेव सर्वासुनो नल दर्प दर्पदृप्तरोधरा महामूर्तर महामूर्तरदीतमूर्तिरमूर्तिमा अनेकमूर्तिरुव्यक्तशतमूर्तिश्शतनः एकोऽकस वः कः किं व्यत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गोवराङ्गश्चन्दनाङ्गति वीरः विषमशून्यो घृतशीरचलश्चलः अमानि वर्णतो माान्यो गोकस्वामी त्रिलोकदिकर सुमेधा मेधतो धन्य सत्यमेधा धर धरह तेतो वृशोद्युतिधर सर्वशास्त्रव्रताम वरह प्रग्रहो निग्रहो वैग्रो नयक श्रृंगो गगराग्रदह चत्रमर्तिष्टत्रपा उच्चत्र व्यूहिष्टत्र चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावरतो निवृत्तात्मा दृजयो दुरदिक्रमः दुर्लभो दृगमो दृगो दुरावासो दुरार्यः शुभाङ्गो लोकसारङ्गस्तुस्तन्तु वरधनः इन्द्रकर्म महाकर्माकृतकर्मा कृतागमः सुन्दरः सुन्दो रत्नोचनः शृङ्कीर्तयन्तः सर्वविद्य सुवर्णबिन्दुरक्षोभ्यः सर्वः कुमुदः कुन्दरः कुन्दः परजन्यः पावनो निलः

अधृतस्वधृतस्वास्यप्राक्वंशो वंशवर्धनः भारभृत्तरिदो योगी योगीश सर्वकामदः आश्रमश्रवणक्षामस्वपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डोदमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् ्रोतुर्हुत भुग्विभुः रविरविरोचनः सूर्यः सविता रविलोचनः अनन्तो हुत भुग्भोक्ता भुग सुखदो लीकरोग्रजः अनिर्विण्णः सदा मर्षिलोकाधिष्ठानमुद्भुतः पिलः कपि स्वस्ति धस्ति ह्रस्वस्ति स्वस्ति धस्ति दक्षिणः अरुद्रः कुण्डली चक्री विक्रम्यूर्जितशासनः शब्दादिकशब्दसह शिशिरः शर्वरीकरः वक्रोरप्रेशरो दक्षो दक्षिणक्षमिणाम्बरः निवीत पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्नाशनः वीरः रक्षणः सन्तोदीपनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीरितमञ्जुरभयापहः चतुरस्रोतोभीरात्माविदुषो व्यादिशो दुषः

सर्वप्रहरणायुध ॐ नम इति वनमाली गधीशारङ्गीशङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुरो वनमाली वासुदेवोऽभिरक्षतोमालीगधीशारङ्गीशङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुरो वासुदेवोऽभिरक्षतो श्रीवासुदेवोऽभिरक्षतो श्री रक्ष। ॐ नम इति श्रीराम राम रामीतिरमे रामे मनोरमे සහස්්‍රනාාම තත්තුල්ලෙම් ්‍රාමණන වරාන්නේ ශ්‍රීරාමරාමරාමි තිීරමේරාමි මනෝරමේ සහස්්‍රනාාම ොත්තුල්ලෙම් බ්‍රාමණ වරාණනේ ශ්‍රීරාබරාමරමී තිරමේරාමි මුණුවොරමේ සහස්්‍රනාම තොත්තුල්ෙම් බ්‍රාමනාම වරණන්නේ ශීරාමරාමරාමි තිරමේරාමි මනෝරමි සහස්්‍ර නෝමත්තුල්ලෙම් බ්‍රාමණ මවරාන්නේ ශ්‍රීරාමනාම බරාන්න ඕම්නමයිතිී. अच्युतानन्तगोविन्दरामोच्चारणभीषजा नश्यन्ति सकला रोगासत्यं सत्यं वदाम्यहम् अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्

கோவிந்தாய நம அச்சுதாய நம அனன்ய நமவிம அச்சுதய நனந்தய நோவிந்தய நச்சு நம அனன்ய நமவி அச்சுதய நம அனன்ய நமவிம அச்சுதய நம அனன்ய அச்சுதாய அச்சுதய நனந்தய ந

ய நம அச்சுத்தய நம அனன்ய நமவிய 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 நம அச்சுத்தய நம അനന്യമ ഗോവിന്ദയ അച്ഛതമ അനന്യമ ഗോവിന്ദയ നമ അച്ഛതമ അനന്യമ ഗോവിന്ദയ നമ അച്ഛതമ അനന്യമ ഗോവിന്ദയമ അച്ഛതമ അനന്യമ ഗോവിന്ദയ നമ അച്ഛതമ അനന്യമ गोविंद नम अच्युताय नम अनंताय नम गोविंदय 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 नम अच्युताय नम अनंताय नम

അനന്യ നമ ഗോവിന്ദയ അച്ഛത അനന്യ നമ ഗോവിന്ദയ അച്ുത അനന്യമ ഗോവിന്ദയ അച്ുത അനന്യമ ഗോവിന്ദയ നമ അച്ുത അനന്യമ ഗോവിന്ദയ നമ അച്ുത அனந்தய நமவிந்தய நம அச்சு நம அனன்ய நமவி அச்சுதய நனந்தய நோவிந்தய நச்சு நனந்தய நோவி அச்சுதய நம கோவிந்தாய நோவி அச்சுதாய ந अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः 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 अनन्ताय नमः गोविन्दायनमः अच्युताय नमः अनन्ताय नमः गोविन्दायनमः अच्युताय नमः അനന്യമ ഗോവിന്ദയമ അച്ുതായ നമ അനന്മ ഗോവിന്ദയമ അച്ഛതയ അനന്യമ ഗോവിന്ദയമ അച്ഛതയ അനന്യമ ഗോവിന്ദയമ അച്ുതായമ അനന്യമ ഗോവിന്ദയമ अच्युताय नम अनंता नम गोविंदय नम अच्युताय नम अनताय नम गोविंदय नम अच्युताय नम अनताय नम गोविंदय नम अच्युताय नम अनताय नम गोविंद नम अच्युताय नम अय नम गोविंदय नम अच्युताय नम अय नम गोविंद नम

அனந்தய நமவிய நம அச்சுத்தய நம அனன்ய நமவிந்தய நம அச்சுதய நம அனன்ய நமவிந்தய நம அச்சுதய நம அனன்ய நமவி அச்சுதய நம அனன்ய நமவிந்தய நம அச்சு अच्युताय नमः अनंताय नमः गोविन्दाय नमः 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 अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः ध्रुवारदेवादिनिपायपालं संसारसिन्धोरपरञ्चकूलं कृष्णाप्रदत्ताक्षयसं सम अलनी लम धितहे ममालम विश्वस्य मूलम विरोय लम भिक्षमीदि लोलम भुवने कपालम भक्तारवलम धलमनीवरम उलोखलम धराबरेण वद्धकरशम भवम रोहिनप तयत

भजामि देवं दुरितोखरा वन्दय